महोदया संस्कृत कार्यक्रमस्य भवन्तः सर्वेषां सुस्वागतम्। मम नाम अन्नपूर्णा। मम नाम रम्या। अध्यतन कार्यक्रमस्य आवां निर्वाहिके। अस्तु रम्या भगिनी, भगिनी इत्युक्ते सिस्टर्, रम्या भगिनी। रम्या भगिनी, अनेकाः बालाः सन्ति आटिपि मध्ये, बालानां कृते कक्षाः अपि चलन्ति। आम्, उत्तमं। परन्तु यदा बालाः पठन्ति संस्कृतं, तत् समये बालानां मातापितरः अपि किञ्चित् करोति वा? आम्, बालगणस्य मातापितरः उत्साहेन गीतं गायन्ति। उत्साहेन गीतं गायन्ति? कुत्र सन्ति मातापितरः सर्वे? आगच्छन्तु, गीतस्य किञ्चित् विवरणं करोति वा? आम्, बालगणस्य मातापितरः वदन्ति इति, संस्कृतभाषा सर्वश्रेष्ठभाषा। संस्कृतभाषायां गीतं सन्ति, नृत्यं सन्ति, शास्त्रमस्ति, विज्ञानमस्ति, सर्वं ज्ञानं प्राप्तुं शक्नुमः। ते वदन्ति पाठे एव संस्कृतम्। उत्तमं, सर्वे जनाः शृण्वन्तु, मोदन्तु च। Thank you.
भवतु।